నగర్ వెంకటేశ్వర కాలనీలో కొలువై ఉన్న శ్రీ లక్ష్మీ హయగ్రీవ స్వామి దేవాలయంలో శ్రావణ నక్షత్రాన్ని పురస్కరించుకొని విశేష పూజాది కార్యక్రమాలను నిర్వహించారు. మహబూబ్ నగర్ వెంకటేశ్వర కాలనీలో కొలువై ఉన్న శ్రీ లక్ష్మీ హయగ్రీవ స్వామి వారికి శ్రావణ నక్షత్రం సందర్భంగా విశేష పూజాది కార్యక్రమాలు అభిషేకాన్ని నిర్వహించారు. శ్రీ లక్ష్మీ హయగ్రీవ సేవా సమితి సభ్యులు అర్చకులు ఈ యొక్క పూజ మహోత్సవాలలో పాల్గొన్నారు. ఆలయంలో శ్రావణ నక్షత్రాన్ని పురస్కరించుకొని స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. స్వామివారి జన్మ నక్షత్రమైన శ్రావణ నక్షత్రం సందర్భంగా తెల్లవారుజాము నుండి స్వామివారికి విశేష పూజలు, అభిషేకాలు, అర్చనలు నిర్వహించి పూలమాలలతో శోభాయమానంగా అలంకరించారు. అనంతరం భక్తులకు తీర్థ ప్రసాదాలు పంపిణీ చేశారు. पुनन्तु ब्रह्मणस्पति ब्रह्मभूता पुनातु माम्. तुलसीकाष्ठेन दन्तधावनं कृत्वा ॐ तद्विष्णो परमं पदं सदा पश्यन्ति सूर्यः दिवीव चक्षुरातनं तद्विष्णो परमं पदं सदा पश्यन्ति सूर्यः दिवीव चक्षुराततं. जिह्वानिर्लेखनं कृत्वा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. द्वासो वर्णैः गण्डूषागमनं समर्प्य ॐ द्वासो वर्णो सैजोसखायो समानं वृक्षं परिसस्वजाते तयोरन्यः पिप्पालं साध्यत्वनश्नन्नन्यो अभिजाकशीति. ॐ द्वासो वर्णो सैजोसखायो समानं वृक्षं परिसस्वजाते तयोरन्यः पिप्पालं स्वाद्यत्वनश्नन्नन्यो अभिजाकशीति. वामदेव्येति तैलोदकं गृहीत्वा ॐ वामदेव्येन साम्ना वषट्कारेण वज्रेण परजानिन्द्रेण सयुजो भयगं साधक्यामवृतन्यतः गृणन्तो वृत्राण्यः प्रति. ॐ वामदेव्येन साम्ना वषट्कारेण वज्रेण परजानिन्द्रेण सयुजो भयगं सा सख्यामवृतन्यतः गृणन्तो वृत्राण्यः प्रति. वामदेव्येन साम्ना वषट्कारेण वज्रेण परजानिन्द्रेण सयुजो भयगं सा सख्यामवृतन्यतः गृणन्तो वृत्राण्यः प्रति. गन्धद्वारामिति गन्धोदकं पूरयित्वा गन्धद्वारां दुरादर्शां नित्यपुष्पकाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिनो भक्वये श्रियम्. आपोहिष्ठामयोस्तान ऊर्जे ददातमर्याय चक्षुषे योऽसितमोरसस्य धारयते नमः श्रीमातरः. मूर्धान दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं कविं राजम् अतिथिजनानामाधर्णाभात्रं जनयन्त देवाः
जातवेदोपत्नं निर्वृतिं मम पशुश्च मह्यमावह जीवनं च दिशो दश बाहुभ्यां भूष्णोस्ताभ्याम् आरदे ॐ दधिक्रावन्नो आकाशं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयुगुंसितारिषत् ॐ दधिक्रावन्नो ग्रावन्नो अकारुषं जुष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयुगुंसितारिषत् आप्यायस्व समेधुते विश्वदत्सोमवृष्णियं भवावादस्य सङ्गते ॐ आप्यायस्व समेधुते विश्वदत्सोमवृष्णियं भवावादस्य सङ्गते ॐ मधुवातारुताय ते मधुक्षरन्ति सिन्धवः संतोषधीः मधुमत्तमुदोरते मधुमत्पार्थिवगुम्रजः मधुज्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्वीर्गावो भवन्तु नः ॐ या परिणीर्या अबला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदा स्थानो मुञ्चन्त्वगुंहसः ॐ घृतं मिमिक्षिरे घृतमस्य योनिर्घृते श्रितो घृतमवस्य धामा अनुष्वधमावह वादयस्य स्वाहा घृतं वृषमभक्षहव्यम् ॐ नरवृषो वै नारायणो कामयधः प्रजा सृजवर्णेतवसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाक्या लक्ष्मीः उपैतु मां देव सकः कीर्तिश्च मणिना सह साधुर्भूतोऽस्मिरास्तेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमधिं च सर्वान्निर्नुदमेरुदात् गन्धद्वारां दुरादर्शां च पुष्टां करीषिणीः ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् काममाकोतिं वाचः सत्यमसीमहि पशूनागुं रूपमन्नस्य मयि श्रीश्रयतां यशः कदमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्सजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवी मातरगृह्यं वासय मे कुले आर्द्रां यत्कर्णीं पुष्टिं पिङ्गळां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं नरवादवेदो महावः आर्द्रां यत्कर्णीं यष्टिं सुमङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां
स्वतजे नमः सखीनां पुरोगानां चक्षुषे नमो दिवै नमः पृथिव्यैः सप्रससभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमाजिर्वासदः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारं कुर्यात् प्राणानायम्या अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुलुम्बिनः जगद्रक्षणार्थमुदीर्णस्य श्रीलक्ष्मी हयग्रीवस्वामिनः मासावधिक्रियमाणश्रवणनक्षत्रप्रयुक्तेन स्वामिनः श्रीहयग्रीवस्वामिनः श्रीलक्ष्मीदेव्योः सह पाणिग्रहणकल्याणमहोत्सवाख्यम् अस्य जमानस्य गोत्रोद्भवस्य षडमर्षणगोत्रोद्भवस्य श्रीनाथ शर्वनामदेश रङ्गनायकम्मनाम्याः हर्षवर्धन शर्वनामदेशस्य सह कुटुम्बानां नन्दिकट्लगोत्रोद्भवस्य लक्ष्मीनारायणनामदेश सुकन्यानाम्याः रवितेजनामदेशस्य स्वातीनाम्याः कार्तीकतेजनामदेश सुप्रजानाम्याः धृतिधरानाम्याः सह कुटुम्बानां तानोळ्ळगोत्रोद्भवस्य रवीन्द्ररेड्डिनामदेश विद्युल्लतानाम्याः सह कुटुम्बानां धर्मगोत्रोद्भवस्य श्रीनिवासनामदेशस्य उषामानसानाम्याः अद्वैत श्रीमान्नामदेशस्य सह कुटुम्बानां स्वयंभुवगोत्रोद्भवस्य श्रीहरिनामदेश रमादेवीनाम्याः वीक्षितानाम्याः विशालनामदेशस्य सह कुटुम्बानां पुण्यशीलगोत्रोद्भवस्य विजयकुमारनामदेश पद्मावतीनाम्याः नारायणनामदेश देविकानाम्याः रियानाम्याः वरुन्दीप श्रीहर्षितानाम्याः सह कुटुम्बानां दादिपापोळ्ळगोत्रोद्भवस्य श्रीनिवासनामदेशस्य राज्यलक्ष्मीनाम्याः सह कुटुम्बानां जिङ्कलगोत्रोद्भवस्य परमेश्वरनामदेशस्य अपर्णानाम्याः भवर्षानाम्याः सुप्रतीकनामधेयस्य सह कुटुम्बानां कपिलमहामुनिगोत्रोद्भवस्य कश्यपचक्रवर्तिनामधेयस्य गोविन्दराजनामधेयस्य सह कुटुम्बानां बुधनकुलगोत्रोद्भवस्य नरसिंहय्यनामधेयस्य वरलक्ष्मीनाम्याः विनोद कुमार नामदेश नव्यनंदिनी नाम्याः विक्रम शेट्टी नामदेशस्य सह कुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य राघवाचार्य नामदेश पद्मा नाम्याः अरुण नामदेशस्य श्री साहिती नाम्याः श्री धृति नाम्याः सह कुटुम्बानां भारद्वासगोत्रोद्भवस्य श्रीरामचंद्रमूर्ति नामदेश कलावती नाम्याः वेंकटराघव फणीन्द्र नामदेश कृष्णसौम्या नाम्याः प्रद्युम्न कार्तिकेय नामदेशस्य विष्णुहृण्मयी नामधेयस्य सह कुटुम्बानां पगडशालगोत्रोद्भवस्य निरदानाम्याः सह कुटुम्बानां भारद्वासगोत्रोद्भवस्य श्रवणकुमार नामधेयस्य राज्यलक्ष्मीनाम्याः भार्गवा नामधेयस्य श्रावणी नाम्याः नरसिंहाचार्य नामधेयस्य रमादेवी नाम्याः नीरज नामधेयस्य सौजन्या नाम्याः अभिर्नामधेयस्य सव्यान् नामधेयस्य शरच्चन्द्र नामधेयस्य धात्रिजा नाम्याः वासुदेव शर्मा नामधेयस्य श्रीदेवी नाम्याः वैभवदेशिकन् नामधेयस्य अभिराम नामधेयस्य नारायणाचार्य नामधेयस्य जयन्ती नाम्याः सुषेणवल्लभ नामधेयस्य सह कुटुम्बानां षडमर्षणगोत्रोद्भवस्य राघवाचार्य नामधेयस्य किरणकुमार सौजन्या नाम्याः शरण्या नाम्याः सह कुटुम्बानां भारद्वासगोत्रोद्भवस्य गोपालकृष्ण नामधेयस्य गोदावरी नाम्याः सरसिजा नाम्याः श्रीनिवास नामधेयस्य पद्मजा नाम्याः सह कुटुम्बानां कौशिकगोत्रोद्भवस्य राधिका नाम्याः रामानुजन नामधेयस्य सह कुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य सम्पत्कुमाराचार्य नामधेयस्य रङ्गनायकम्म नाम्याः सह कुटुम्बानां कौंडिन्यसगोत्रोद्भवस्य मोहनकुमार नामधेयस्य हेमन्तकुमार नामधेयस्य लक्ष्मीमानसा नाम्याः अमेवर्षी नाम्याः सह कुटुम्बानां श्रीवत्सगोत्रोद्भवस्य रामनाथन नामधेयस्य श्रावणी नाम्याः विशाचक्रवर्ति नामधेयस्य साकेतराम नामधेयस्य शशिरूपादेवी नाम्याः सह कुटुम्बानां भारद्वासगोत्रोद्भवस्य जयलक्ष्मम्म नाम्याः प्रवीणकुमार नामधेयस्य श्रीविद्या नाम्याः सह कुटुम्बानां हरितसगोत्रोद्भवस्य राजगोपालाचार्य नामधेयस्य लक्ष्मीनारायण कल्याण नामधेयस्य लक्ष्मीनारायण कार्तिक नामधेयस्य सह कुटुम्बानां
षडमर्षणगोत्रोद्भवस वसन्तकुमारनामदेश शृङ्गारम्भनाम्याः स्वकुटुम्बानां हरितसगोत्रोद्भवस वरप्रसादनामदेश माधवीनाम्याः स्वकुटुम्बानां षड्वर्षणगोत्रोद्भवस वेणुगोपालाचार्यनामदेश विजयलक्ष्मीनाम्याः रविकिरण श्रीविद्याप्रहास प्रेरणानाम्याः स्वकुटुम्बानां भारद्वाजगोत्रोद्भवस रामशर्मनामदेश अर्चनानाम्याः स्वकुटुम्बानां हरितसगोत्रोद्भवस गोवर्धन शर्मनामदेश सत्यप्रभानाम्याः स्वकुटुम्बानां काश्यपसगोत्रोद्भवस लक्ष्मीनाम्याः पार्थो नामदेस्याः स्वकुटुम्बानां हरितसगोत्रोद्भवस्य पार्थसारथनामदेश सन्ध्याराजनाम्याः स्वकुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य लक्ष्मणाचार्यनामदेस्य राज्यलक्ष्मीनाम्याः सहकुटुम्बानां हरितसगोत्रोद्भवस्य यादगिराचार्यनामदेश बकुलादेवीनाम्याः वृष्टिकृष्णनामदेस्य दीप्तिनाम्याः अमृतहितैषिणीनाम्याः सहकुटुम्बानां भारद्वाज गोत्रम भारद्वाजगोत्रोद्भवस्य रामकृष्णनामदेश नीलकमल नामधेयस्य सहकुटुम्बानां पगडिपालगोत्रोद्भवस्य स्वामिनामदेश पद्मावतीनाम्याः सहकुटुम्बानां ग्रन्थशिलगोत्रोद्भवस्य शिवकुमारनामदेश लक्ष्मीनाम्याः अञ्जनेयनाम्याः अनुषानाम्याः सहकुटुम्बानां बोधिनीलगोत्रस्य हरिप्रसादनामदेस्य लक्ष्मीनाम्याः विश्वनाथ श्रीनिवासनामदेस्य सहकुटुम्बानां गुण्डकुलगोत्रोद्भवस्य विजयकुमारनामदेस्य राजेश्वरीनाम्याः सहकुटुम्बानां तिरुषट्लगोत्रोद्भवस्य गुण्डैगुप्तनामदेस्य निर्मलानाम्याः सहकुटुम्बानां అందరూ మమ సహ కుటుంబానాం సహ బాంధవానాం ఆయుః ఆరోగ్య ఐశ్వర్య ధన ధాన్య పుత్ర పౌత్ర అభివృద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణార్థం సంకల్పిత సకల కార్య దిగ్విజయ సిద్ధ్యర్థం మాసావధి క్రియమాణ శ్రవణ నక్షత్ర ప్రయుక్తేన శ్రీ హయగ్రీవ స్వామినః శ్రీలక్ష్మీ దేవ్యో సహ పాణిగ్రహణ తిరుకల్యాణ మహోత్సవం ఆచార్య శ్రీహస్తేన కరిష్యే. పనేసియా మెరిడియన్ హాస్పిటల్స్ ప్రతి సామాన్యుడికి అందుబాటులో అంతర్జాతీయ వైద్య ప్రమాణాలతో వైద్యం, 24 గంటల అంబులెన్స్ సర్వీసుతో పాటు అత్యవసర సేవలతో ఏర్పాటైన చికిత్సా విభాగం. మా దగ్గర గుండె సంబంధిత, మూత్రపిండ, కాలేయ, కంటి జబ్బులకు, మోకాళ్ల శస్త్రచికిత్సతో పాటు కోవిడ్-19, బ్లాక్ ఫంగస్ వంటి వైరస్లకు, అన్ని రకాల ఆరోగ్య సమస్యలకు నమ్మకమైన అత్యాధునిక వైద్య చికిత్సను అందిస్తున్న హాస్పిటల్ పనేసియా మెరిడియన్ హాస్పిటల్స్. మీ ఆరోగ్య సమస్య ఏదైనా ఇప్పుడు పరిష్కారం సాధ్యం. సంపూర్ణ ఆరోగ్యం కోసం సంప్రదించండి పనేసియా మెరిడియన్ హాస్పిటల్స్, ఆపోజిట్ భీరంగూడ కమాన్, ఆర్సీపురం, సంగారెడ్డి డిస్ట్రిక్ట్, పిన్ కోడ్ 502032. సంప్రదించాల్సిన ఫోన్ నెంబర్ 0845524177 మరియు 7893757770.